अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। महाराष्ट्र विधानसभाध्यक्षपदार्थम् अद्य पूर्वाह्नं यावत् भवेत् नामाङ्कनम्। भाजपा इत्येतद्दलपक्षतः पूर्वाध्यक्षस्य राहुल नार्वेकरस्य नाम सर्वतः अग्रे। तावत् श्वः भवेत् निर्वाचनम्। दिल्ली विधानसभा निर्वाचनार्थं भाजपा इत्येतत् दलमपि कटिबद्धं। निर्वाचनोद्घोषणात् परम् अद्य प्रभृति आरभेत सर्वेषु विधानसभाक्षेत्रेषु तत्पक्षतः परिवर्तनयात्राः। विदेशमन्त्री डॉक्टर एस जयशंकरः बहरीन यात्रायाम् अद्य मनामा संवादक्रमे भवेत् सम्मिलितः। अपरत्र रक्षामन्त्री राजनाथ सिंहः अपि अद्य प्रभृति रशिया देशस्य त्रिदिवसीय यात्रायाम्। सीरिया देशे विद्रोही स्थितिः गम्भीरा। होम्स नगरे आधिपत्यात् परं विद्रोहिणः अग्रेसराः राजधानीं दमिश्कं प्रति। राष्ट्रपतेः असदस्य 24 वर्षावधिकं प्रशासनं साम्प्रतं भीतिमयम्। अपि च एडिलेड निकषस्पर्धायाः तृतीये दिने 5 स्तोभहानिपूर्वकात् 28 धावनाङ्कतः अग्रे भारतम् आरभेत स्वक्रीडाक्रमम्। भारतं साम्प्रतमपि 29 धावनाङ्केभ्यः पृष्ठं सत् सङ्कटापन्नम्। साम्प्रतं वार्ताः विस्तृतीकृताः। BAPS इत्येतस्य संस्थानस्य कार्यकर सुवर्णमहोत्सवं ह्यः प्रधानमन्त्री नरेन्द्र मोदी सम्बोधितवान्। अहमदाबादनगरस्थिते नरेन्द्र मोदी क्रीडाङ्गणे आयोजिते एतस्मिन् समारोहे प्रधानमन्त्री दृश्यश्रव्यमाध्यमेन सम्मिलितः जातः। असौ स्वीये सम्बोधने BAPS इत्येतस्य संस्थानस्य लक्षशः सेवाभावतत्पराणां स्वयंसेवकानां प्रशंसनम् अकरोत्। असौ उक्तवान् यत् प्राकृतिकापद् भवतु अन्या काचित् कठिना परिस्थितिः वा एते सेवाभावतत्पराः सर्वदैव परिवारभावेन सेवां कुर्वन्ति इति। प्रधानमन्त्री यूक्रेन युद्धावधौ भारतीय नागरिकाणां सुरक्षित निकासपरम् अभियानम् अपि स्मृतवान्। प्रधानमन्त्री उक्तवान् यत् तदा सेवाभावतत्पराः एते एव स्वयंसेवकाः पोलेण्ड देशं प्राप्तवतां जनानां सहायतां कृतवन्तः इति। विश्व के 28 देशों में भगवान स्वामीनारायण के 1800 मंदिर, दुनिया भर में 21,000 से ज्यादा आध्यात्मिक केंद्र, सेवा के अलग अलग प्रकल्पों का काम दुनिया जब ये देखती है तो वो इसमें भारत की आध्यात्मिक विरासत, आध्यात्मिक पहचान के दर्शन करती है। ये मंदिर भारत के सांस्कृतिक प्रतिबिंब है। विश्व की सबसे प्राचीन जीवंत संस्कृति के केंद्र है। कोई भी व्यक्ति जब इनसे जुड़ता है तो वो भारत के प्रति आकर्षित हुए बिना नहीं रहता। तत्रैव नाम BAPS इत्येतस्य संस्थानस्य कार्यकर महोत्सवे केन्द्रीय गृहमन्त्री अमित शाहः अपि सम्मिलितः जातः। सहस्रशः सेवाभावतत्पराणां स्वयंसेवकानाम् उपस्थितिः एतत् आयोजनं चिरस्मृतमकरोत्। गुजरातराज्यस्य मुख्यमन्त्री भूपेन्द्र पटेलः अथ अनेके गणमान्याः च तत्र महोत्सवे सम्मिलिताः अभवन्। महाराष्ट्र विधानसभायै अद्यतनं दिनं किञ्चन विशिष्टं भवेत्। तत्र विधानसभायाः अध्यक्षपदाय नामाङ्कनं कर्तुम् अद्य पूर्वाह्नं यावत् समयः निर्धारितः अस्ति। शनिवासरं यावत् कश्चिदपि नामाङ्कनप्रपत्रं न पूरितवान्। यद्यपि महायुत्याः संख्याबलम् अवलोक्य अध्यक्षीयं निर्वाचनं निर्विरोधं भवेत् इति सम्भावना अस्ति। वस्तुतः मध्याह्नं यावदेव विधानसभाया अध्यक्षस्य नामविषये काचित् स्पष्टता भवेत् इति अनुमीयते।
दिल्ली विधानसभा निर्वाचनम् आलक्ष्य भाजपेति दलेन नूतनम् उद्घोषवाक्यं प्रकाशितम् अस्ति। एतत् च निर्वाचनपरम् उद्घोषवाक्यमस्ति, अब नहीं सहेंगे, बदल के रहेंगे इति। अनेनैव उद्घोषवाक्येन सह भाजपादलम् आम आदमी पार्टी इत्येतद्दलं विरुध्य निर्वाचनसङ्गरे अवतरेत्। भाजपा इत्येतस्मै दलाय आगामि विधानसभा निर्वाचनं महत्त्वपूर्णमुच्यमानमस्ति, यतः विगतेषु 3 लोकसभानिर्वाचनेषु अजस्रं दिल्ल्यां सर्वाणि 7 संख्याकानि लोकसभासनानि विजित्य अपि भाजपादलं विधानसभानिर्वाचनेषु लोकसभानिर्वाचनवत् भद्रप्रदर्शनं कर्तुं नैव प्रभवति। ऐषमः च भ्रष्टाचार, वायु प्रदूषण, यमुना प्रदूषण, आयुष्मान योजना इत्यादि सहितम् अनेकेषु प्रकरणेषु 10 वर्षावधिकं केजरीवाल प्रशासनं विरुध्य भाजपादलं प्रचारं कुर्यात्। दिल्ली विधानसभा निर्वाचनक्रमे भाजपादलं 70 विधानसभा क्षेत्रेषु तावत् परिवर्तनयात्राः अपि अद्य प्रभृति एव आरभेत। रक्षामंत्री राजनाथ सिंह अद्य प्रभृति 10 दिनाङ्कं यावत् 3 दिवसीयाम् आधिकारिकीं रशियादेशीयां यात्रां कुर्यात्। एतस्मिन् अवधौ असौ मास्को इत्यत्र रशियादेशस्य रक्षामन्त्रिणा आन्द्रे बेलोसोव इत्येतेन सह भारत-रशियादेशयोः अन्तः प्राशासनिकायोगस्य 21तमे उपवेशने साध्यक्षतां कुर्यात्। उपवेशने देशयोः मिथः रक्षासहयोगस्य समीक्षानुगुणं साम्प्रतिकेषु वैश्विकप्रकरणेषु चर्चा भवेत्। रक्षामन्त्री मॉस्को इत्यत्र अज्ञातसैनिकस्य समाधिस्थले श्रद्धाञ्जलिम् अर्पयेत्, अथ तत्र निवसन्तं भारतीयसमुदायमपि विशिष्य सम्मिलेत्। विदेशमन्त्री डॉक्टर एस जयशंकरः कतर यात्रायाः अनन्तरं बहरीन देशस्य राजधानी मनामा इत्यत्र प्राप्तवान्। बहरीन यात्रावधौ विदेशमन्त्री अद्य मनामा संवादक्रमस्य 20तमे संस्करणे सम्मिलितः भवेत्। IISS इत्येतत् अन्ताराष्ट्रियं शोधसंस्थानं क्षेत्रीयं सुरक्षासम्मेलनम् एतत् आयोजयति, यत्र डॉक्टर जयशंकरः अद्य विशेषसत्रे स्वविचारान् समुपस्थापयेत्। अपरत्र सीरिया देशे विद्रोही स्थितिः गंभीरा जाता अस्ति। होम्स नगरे आधिपत्यात् परं विद्रोहिणः सर्वे राजधानीं दमिश्कं प्रति अग्रेसराः सन्ति। राष्ट्रपतेः असदस्य तावत् 24 वर्षावधिकं प्रशासनं साम्प्रतं भीतिमयं जायमानमस्ति। भाजपा इत्येतस्य दलस्य नेता अनुराग सिंह ठाकुरः हिमाचलप्रदेशस्य चिन्त्यां वित्तीयस्थितिम् अभिलक्ष्य साम्प्रतिकं राज्यप्रशासनम् अधिक्षिप्तवान्। कांग्रेसदलीयं शीर्षनेतारं नाम राहुल गान्धिम् उद्दिश्य तेन उक्तं यत् कांग्रेसदलीये प्रशासनक्रमे राहुलानुमोदिता प्रशासनसञ्चालननीतिः हिमाचलप्रदेशस्य वित्तीयस्थितिं दिनानुदिनं चिन्ताकरीं विदधाति इति। सूचना प्रसारण राज्यमंत्री डॉक्टर एल मुरुगन इत्यसौ मिथ्या भ्रामक वार्तादिकं लोकतंत्रशक्त्यै निर्बलकारकं प्रतिपाद्य एवं विधानां वार्तानां सूचनानां च संप्रसारं यथासंभवं न्यूनीकर्तुं प्रशासनस्य प्रतिबद्धतां पुनरपि प्रकटितवान्। राज्यसभायां लिखिते उत्तरे डॉक्टर मुरुगन इत्यसौ निरूपितवान् यत् प्रशासनस्य पार्श्वे अनेक जनसञ्चार साधनेभ्यः मिथ्या भ्रामक वार्तादीनां प्रसारम् अवरोद्धुं वैधानिकं संस्थागतं च तन्त्रजातमस्ति इति। तदनुसारेण मन्त्रालये अपि तथ्यान्वीक्षणम् आलक्ष्य एककं स्थापितं यद् अन्तर्जालगतेषु विविधेषु फलकेषु तथ्यान्विताः एव वार्ताः सूचनाः वा जनता समक्षं पुरस्करोति। IIT मद्रास इत्येतत् प्रसिद्धम् आधुनिकप्रविधिशिक्षा संस्थानं स्वीयशोधनवाचारादिभिः भारतं न केवलं शिक्षाक्षेत्रे एव प्रत्युत विज्ञानप्रविधिगतयोः क्षेत्रयोः अपि शीर्षस्थानं प्रतिनयति। एतस्मिन्नेव क्रमे शिक्षामन्त्रालयेन संस्थानस्य प्रशंसां विधाय तदुपलब्धीनां प्रकाशनं सामाजिकान्तर्जालफलके अपि कृतम्। एतासु उपलब्धिषु शैक्षिकी वैश्विकविस्तृतिः, नासा इत्येतेन सह शोधकार्यम्, अन्तरिक्षप्रविधिगताक्रान्तिः अथ क्रीडा स्वास्थ्यसेवादिषु नवप्रविधिगतानि शोधकार्याणि च सम्मिलितानि सन्ति। शिक्षा मंत्रालय ने हमारे IIT मद्रास के बारे में सोशल मीडिया में जो कुछ अचीवमेंट्स था उसके बारे में हाईलाइट किया है, सोशल मीडिया में शेयर किया है। विश्वगुरु का जो कुछ ऑब्जेक्टिव
हमारे एजुकेशन सिस्टम को बाहर देशों में उनका अवेयरनेस और इम्प्लीमेंट करने के लिए हम प्रयत्न करना है। इसी से ही हम एक नॉलेज सुपर पावर हो जाता है और इसी से हम ये विश्व गुरु का स्टेटस हमें मिलेगा। नासा इत्येतया विशिष्टसंस्थया सह IIT मद्रास् इत्येतत् संस्थानम् अन्तरिक्षगत बहुविधौषधप्रतिरोधिरोगाणुजातमाधृत्य अपि शोधकार्यं सम्पादयदस्ति। शोधकर्म एतत् अन्तरिक्षयात्रिकाणां स्वास्थ्यसंरक्षणोद्देश्येन सह विधीयमानम्। अवधेयमेतत् यत् चिकित्सकीयप्रयोगः एषः साक्षात् अन्ताराष्ट्रियान्तरिक्षस्थानके एव जायमानः इति। एतेन सहैव IIT मद्रास् इत्येतस्य शोधकर्तृभिः क्रीडासमये जातानां सूक्ष्मातिसूक्ष्मव्रणादीनाम् अभिज्ञानाय उन्नतोन्नतोपकरणानि विकास्यन्ते। उपकरणानि च एतानि क्रीडास्वास्थ्यसेवाक्षेत्रयोः क्रान्तिकारिपरिवर्तनं समानेतुं क्षमन्ते इत्यवधेयास्पदम्। भारत ऑस्ट्रेलिया देशयोः मध्ये एडिलेड् नगरे जायमानायाः क्रिकेट् क्रीडायाः द्वितीयनिकषस्पर्धायां ह्यः द्वितीयदिवसस्य अवसानकाले भारतेन स्वीये द्वितीये पर्याये 5 स्तोभहानिपूर्वकम् 28 धावनाङ्काः समर्जिताः सन्ति। भारतपक्षतः ऋषभ पंत नीतीशकुमार रेड्डी इत्युभौ अद्य निकषस्पर्धायाः एतस्याः तृतीयदिवसस्य आरम्भं कुर्याताम्। इतः पूर्वं राहुल विराट रोहित इत्येते सम्यक् प्रदर्शनं न विहितवन्तः, अतः भारतं साम्प्रतमपि 29 धावनाङ्कैः पृष्ठं सत् सङ्कटापन्नमेव। ज्ञातव्यमस्ति यत् ट्रेविस हेड इत्यस्य प्रकृष्टशताधिकधावनाङ्कसमर्जनवशात् ऑस्ट्रेलियादलं स्वीये प्रथमे पर्याये 37 धावनाङ्कान् स्रष्टुं समर्थमभवत्। प्रियदर्शकाः, वार्तावल्याः पुनः प्रसारणं भवन्तः यथा विनिर्धारितसमयं नाम अद्य प्रातः 7:30 वीक्षितुं समीक्षितुं च शक्नुवन्ति। तावदधुना पश्यन्तु एतदङ्कसम्बद्धमेव अस्माकं लघुप्रचारचलच्चित्रम् एतत्। ब्राजील देशे सविशेषं जायमानः अस्ति संस्कृतस्य अथ भारतीय संस्कृतेः अपि प्रचारः। भारत सर्वकारस्य उच्चशिक्षामन्त्रालयेन IKS डिविजन इत्यस्य स्थापना कृता। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।